स्तव नारायण उवाच देवि त्वां स्तोतुमिच्छामि न क्षमा स्तोतुमीश्वर बुद्धेरगोचरां सूक्ष्मां तेजोरूपां सनातनीम् अत्यनिर्वचनीयाञ्च को वा निर्वक्तुमीश्वरः स्वेच्छामयीं निराकाराम् भक्तानुग्रहविग्रहां स्तौमि वाङ्मनसोपारां किं वाहं जगदम्बिके परां चतुर्णां वेदानां पारबीजं भवार्णवे सर्वसस्यादिदेवीं च सर्वासामपि सम्पदां योगिनां चैव योगानां ज्ञानानां ज्ञानिनां तथा वेदानां वैवेदविदां जननीं वर्णयामि किं यया विना जगत् सर्वमबीजं निष्फलम् ध्रुवं यथास्तनन्धयानाञ्च विना मात्रा सुखं भवेत् प्रसीद जगतां माता रक्षास्मानतिकातरान् वयम् त्वच्छरणां भोजे प्रपन्ना शरणं गता नमः शक्तिस्वरूपायै जगन्मात्रे नमो नमः ज्ञानदायै बुद्धिदायै सर्वदायै नमो नमः हरिभक्तिप्रदायिन्यै मुक्तिदायै नमो नमः सर्वज्ञायै सर्वदायै नमो नमः कुपुत्रा कुत्रचित्सन्ति न कुमात कुत्रापि कुमातरः कुत्र माता पुत्रदोषम् तम् विहाय च गच्छति स्तनन्दयेभ्य इव मेहे मातर्देही दर्शनं कृपां कुरु कृपा सिन्धो भक्तवत्सले इत्येवम् कथितं वत्स पद्मायाश्च सुखदं मोक्षदं सारं शुभदं शुभदम् प्रदम् इदं स्तोत्रं महापुण्यं पूजाकाले च यः पठेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिखण्डे द्वाविंशोऽध्याये नारदनारायणसंवादे श्रीलक्ष्मीस्तवः श्रीलक्ष्मीद्वादशनामस्तोत्रम् श्रीदेवी प्रथमं नाम द्वितीयमृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थी लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्तमं तु वरारोहा अष्टमं हरिवल्लभा नवमं शाङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं तु लक्ष्मी स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि यः पठेन्नरः आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदम् इति श्रीलक्ष्मीद्वादशनामस्तोत्रम्